अथ श्रीशिवरक्षास्तोत्रम्। अस्य श्रीशिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्य ऋषिः, श्रीसदाशिवो देवता, अनुष्टुप्छन्दः, श्रीसदाशिवप्रीत्यर्थं शिवरक्षास्तोत्रजपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु फालमर्धेन्दुशेखरः, नयने मदनध्वंसी कर्णौ सर्वविभूषणः, घ्राणं पातु पुरारातिः, मुखं पातु जगत्पतिः, जिह्वां वागीश्वरः पातु कनकधरांशितिकन्धरः, श्रीकण्ठः पातु मे कण्ठं अस्कन्धो विश्वधुरन्धरः, भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक्, हृदयं शङ्करः पातु जठरं गिरिजापतिः, नाभिं मृत्युञ्जयः पातु कटिं व्याघ्राजिनाम्बरः, सखिनी पातु दिनार्तशरणागतवत्सलः, उरु महेश्वरः पातु जानुनी जगदीश्वरः, जङ्घे पातु जगत्कर्ता गुल्फो पातु गणाधिपः, चरणौ करुणासिन्धुः सर्वाङ्गिनी सदाशिवः, एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिव सायुज्यमाप्नुयात्। ग्रह भूत पिशाचाद्याः त्रैलोक्ये विचरन्ति ये दुराधाशु पलायन्ते शिवनामाभिरचनात्। अभयं करणामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथादिष्टः। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत। श्रीयाज्ञवल्क्य प्रोक्तं शिवरक्षा स्तोत्रम्। ॐ तत्सत्। ॐ श्री पार्वतीपतये नमः। ॐ नमः शिवाय।